वाल्मीकीय रामायणं बालकाण्डं एकोनत्रिंशः सर्गः। अथ तस्य प्रमेयस्य वचनं परिपृच्छतः विश्वामित्रो महातेजा व्याख्यातुमुपचक्रमे इह रामा महाबाहो विष्णुर्देव नमस्कृतः। वर्षाणि सुबहूनीह तथा युगशतानि च तपश्चरणयोगार्थ मुबास सुमहातपः। एष पूर्वाश्रमो राम वामनस्य महात्मनः सिद्धाश्रम इति ख्यातः सिद्धो यत्र महातपः। एतस्मिन्नेव काले तु राजा वैरोच निर्वलिः निर्जित्य दैवतगणान् सेन्द्रान् समरुद्गणान् कारयामास तद्राज्यं त्रिषु लोकेषु विश्रुतः। यज्ञं चकार सुमहा न सुरेन्द्रो महाबलः वलेस्तु यजमानस्य देवः साग्नेयपुरोगमः। समागम्य स्वयं चैव विष्णुर्मुचुरिहाश्रमे वलिर्वैरो च निर्विष्णो यजते यज्ञमुत्तमम्। असमाप्तव्रते तस्मिन् स्वकार्यमभिपद्यतां ये चैनमभिवर्तन्ते याचितार इतस्ततः। यच्च यत्र यथावच्च सर्वं तेभ्यः प्रयच्छति। सत्वं सुरहितार्थाय माया योगमुपाश्रितः वामनत्वं गतो विष्णु कुरु कल्याणमुत्तमम्। एतस्मिन्नन्तरे राम कस्य पोग्नी समप्रभः आदित्या सहितो राम दीप्यमाना इवौजसा। देवी सहायो भगवान् दिव्यं वर्षसहस्रकं व्रतं समाप्य वरदं तुष्टाव मधुसूदनं। तपोमयं तपोराशिं तपोमूर्तिं तपात्मकं तपसा त्वां सुतप्तेन पश्यामि पुरुषोत्तमं। शरीरे तव पश्यामि जगत्सर्वमिदं प्रभो तमनादिर निर्देश्य त्वामहं शरणं गतः। तमुवाच हरिः प्रीतः कश्यपं गतकल्मषं वरं वरय भद्रं ते वरार्होऽसि मतो मम। तच्छ्रुत्वा वचनं तस्य मारीचः कश्यपो ब्रवीत् आदित्या देवतानां च मम चैवानुयाचितं वरं वरद सुप्रीतो दातुमर्हसि सुब्रत। पुत्रत्वं गच्छ भगवन् न दित्या मम चानघ भ्राता भव यवीयास्त्वं शक्रस्यासुरसूदन। शोकार्ताणां तु देवानां साहाय्यं कर्तुमर्हसि अयं सिद्ध्याश्रमो नाम प्रसादात्ते भविष्यति। सिद्धे कर्मणि देवेश उत्तिष्ठ भगवन्नितः। अथ विष्णुर्महातेजा आदित्यां समजायत वामनं रूपमास्थाय वैरोचोनिमुपागमत्। त्रीन् पदानथ भिक्षित्वा प्रतिगृह्य च मेदिनीम् आक्रम्य लोकान् लोकार्थी सर्वलोको हितैरतः। महेन्द्राय पुनः प्रादान् नियम्य वलिमोजसा त्रैलोक्यं च महातेजश्चक्रे शक्रवशं पुनः। तेनैव पूर्वमाक्रान्त आश्रमः श्रमनासनः मयापि भक्त्या तस्यैव वामनस्योपभूज्यते। एनमाश्रममायान्ति राक्षसा विघ्नकारिणः अत्र ते पुरुष व्याघ्र हन्तव्या दुष्टचारिणः। अद्य गच्छामहे राम सिद्धाश्रममनुत्तमं तदाश्रमपदं तात तवाप्येतद् यथा मम। इत्युक्त्वा परमप्रीतो गृह्य राम सलक्षणं प्रविश्यान्नाश्रमपदं व्यौरोचत महामुनिः। शशीव गतनीहारः पुनर्वसु समन्वितः। त्वं दृष्ट्वा मुनयः सर्वे सिद्धाश्रमनिवासिनः उत्पत्योत्पत्य सहसा विश्वामित्रमपूजयन् यथार्हं चक्रिरे पूजां विश्वामित्राय धीमते तथैव राजपुत्राभ्या मकुर्वन्नातिथिक्रियां। मुहूर्तमथ विश्रान्तो राजपुत्रावरीन्दमौ प्राञ्जलिमुनिसार्दूल मुचुतु रघुनन्दनौ। अद्यैव दीक्षां प्रविश भद्रं ते मुनिपुङ्गव सिद्ध्याश्रमो यं सिद्धः स्यात्सत्यमस्तु वचस्तव। एवमुक्तो महातेजा विश्वामित्रो महानृसिः प्रविवेश तदा दीक्षां नियतो नियतेन्द्रियः। कुमारावपि तां रात्रि मूषित्वा सुमहाहितौ प्रभातकाले चोत्थाय
पूर्वां संध्यामुपास्य च प्रशुचि परमं जाप्यं समाप्यं नियमेम च हुताग्निहोत्रमाशीनं विश्वामित्रमवन्दताम्। इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे एकोनत्रिंशः सर्गः।